షిరిడీలో జరుగుతున్న ధూప్ హారతిని ప్రత్యక్ష ప్రసారం ద్వారా చూద్దాం. तुझे गुरुराया दृश्य करे नयनाया पूर्णानंद सुखे काया लाल से हरे गणगाया ऐसा ये दिगंबरा अक्षय रूपावतारा सर्व व्यापक तो श्रुति सारा अणुशयात्र कुमारा बाबा ये सदा सस्वरूपं चिदानन्दकन्दं जगत्स्वभवस्था न संहारहेतुं स्वभक्ते क्षयामः न संहर्षयन्तं नमामीश्वरं सद्गुरुं साईनाथं भवद्भवान्तविधवं समाप्तमीड्यं मनोवागते तं मुनिरध्यानगम्यं जगद्व्यापकं निर्मलं निर्गुणं त्वां नमामीश्वरं सद्गुरुं साईनाथं भवाम्भोधिमगनात् दितानां गणानां स्वपादाश्रिताः